श्री बृहस्पती श्रीबृहस्पतिमन्त्र ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पति ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ॐ देवानां च ऋषीनां च गुरुकाञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषिणां च गुरुंकाञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषिनां च गुरुङ्काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ओ च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलौकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ओ देवानां च ऋषीणां च गुरुं काञ्च न बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं भूतिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ऊ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पति ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुंकाञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुंकाञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ओ च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तङ्गनमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशां तङ्गनमामि ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पति ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुंकाञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ओ च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तन् नमामि ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनी ओ देवानां च ऋषीनां च गुरुं न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुं न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशां तं नमामि बृहस्पति देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुंकाञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तङ्गनमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशां तङ्गनमामि ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनी ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तङ्गनमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतान्त्रिलोकेशां तङ्गणमामि बृहस्पति देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ओ देवानां च ऋषीणां च गुरुंकाञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं भूतिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तङ्गनमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशां तङ्गणमामि ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुं न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि ॐ ऋषीनां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि देवानां च ऋषीणां च गुरुंकाञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुंकाञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ओ च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तङ्गनमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतान्त्रिलोकेशां तङ्गनमामि ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनी ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि देवानां च ऋषिणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ओ देवानां च ऋषीणां च गुरुङ्काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं भूतिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषीणां च गुरुकाञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ओ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पति ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशां तन्नमामि ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि ओ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिनि देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ देवानां च ऋषीणां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पति देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ देवानां च ऋषिनां च गुरुं काञ्च न सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ च ऋषीणां च गुरुङ्कां च सन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिम्